श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। त्रयस्त्रिंशः सर्गः। त्रयस्त्रिंशः सर्गः। हनुमज्जानकी संवादोपक्रमः। हनुमज्जानकी संवादोपक्रमः। सोऽवतीर्य तस्मात्। सोऽवतीर्य तस्मात्। विद्रुमप्रतिमाननः। विद्रुमप्रतिमाननः। सोऽवतीर्य तस्मात्। सोऽवतीर्य तस्मात्। विद्रुमप्रतिमाननः। विद्रुमप्रतिमाननः। विनीतवेषकृपणः। विनीतवेषकृपणः। प्रणिपत्योपसृत्य च। प्रणिपत्योपसृत्य च। विनीतवेषकृपणः। विनीतवेषकृपणः। प्रणिपत्योपसृत्य च। प्रणिपत्योपसृत्य च। सोऽवतीर्य तस्मात् विद्रुमप्रतिमाननः। विनीतवेषकृपणः प्रणिपत्योपसृत्य च। तामब्रवीन्महातेजा। तामब्रवीन्महातेजा। हनुमान् मारुतात्मजः। हनुमान् मारुतात्मजः। तामब्रवीन्महातेजा। तामब्रवीन्महातेजा। हनुमान् मारुतात्मजः। हनुमान् मारुतात्मजः। शिरस्यञ्जलिमाधाय। शिरस्यञ्जलिमादाय। सीता मधुरया गिरा। सीता मधुरया गिरा। शिरस्यञ्जलिमाधाय। शिरस्यञ्जलिमादाय। सीता मधुरया गिरा। सीता मधुरया गिरा। तामब्रवीन्महातेजा हनुमान् मारुतात्मजः। शिरस्यञ्जलिमादाय सीता मधुरया गिरा। कानुपद्मपलाशाक्षी। कानुपद्मपलाशाक्षी। क्लिष्टकौशेयवासिनी। क्लिष्टकौशेयवासिनी। कानुपद्मपलाशाक्षी। कानुपद्मपलाशाक्षी। क्लिष्टकौशेयवासिनी। क्लिष्टकौशेयवासिनी। द्रुमस्य शाखामालम्ब्य। द्रुमस्य शाखामालम्ब्य। तिष्ठसि त्वमनिन्दिते। तिष्ठसि त्वमनिन्दिते। द्रुमस्य शाखामालम्ब्य। द्रुमस्य शाखामालम्ब्य। तिष्ठसि त्वमनिन्दिते। तिष्ठसि त्वमनिन्दिते। कानुपद्मपलाशाक्षी क्लिष्टकौशेयवासिनी। द्रुमस्य शाखामालम्ब्य तिष्ठसि त्वमनिन्दिते। किमर्थं तव नेत्राभ्यां। किमर्थं तव नेत्राभ्यां। वारिस्रवति शोकजम्। वारिस्रवति शोकजम्। किमर्थं तव नेत्राभ्यां। किमर्थं तव नेत्राभ्यां। वारिस्रवति शोकजम्। वारिस्रवति शोकजम्। पुण्डरीकपलाशाभ्यां। पुण्डरीकपलाशाभ्यां। विप्रकीर्णमिवोदकम्। विप्रकीर्णमिवोदकम्। पुण्डरीकपलाशाभ्यां। पुण्डरीकपलाशाभ्यां। विप्रकीर्णमिवोदकम्। विप्रकीर्णमिवोदकम्। किमर्थं तव नेत्राभ्यां वारिस्रवति शोकजम्। पुण्डरीकपलाशाभ्यां विप्रकीर्णमिवोदकम्। सुराणामसुराणां वा। सुराणामसुराणां वा। नागगन्धर्वरक्षसां। नागगन्धर्वरक्षसां। सुराणामसुराणां वा। सुराणामसुराणां वा। नागगन्धर्वरक्षसां। नागगन्धर्वरक्षसां। यक्षाणां किन्नराणां वा। यक्षाणां किन्नराणां वा। का त्वं भवसि शोभने। का त्वं भवसि शोभने। यक्षाणां किन्नराणां वा। यक्षाणां किन्नराणां वा। का त्वं भवसि शोभने। का त्वं भवसि शोभने। सुराणामसुराणां वा नागगन्धर्वरक्षसां यक्षाणां किन्नराणां वा का त्वं भवसि शोभने। का त्वं भवसि रुद्राणां का त्वं भवसि रुद्राणां मरुतां वा वरानने। मरुतां वा वरानने। का त्वं भवसि रुद्राणां का त्वं भवसि रुद्राणां मरुतां वा वरानने। मरुतां वा वरानने। वसूनां वा वरारोहे। वसूनां वा वरारोहे। देवता प्रतिभासि मे। देवता प्रतिभासि मे। वसूनां वा वरारोहे। वसूनां वा वरारोहे। देवता प्रतिभासि मे। देवता प्रतिभासि मे। का त्वं भवसि रुद्राणां मरुतां वा वरानने वसूनां वा वरारोहे देवता प्रतिभासि मे। किं नु चन्द्रमसाहीना। किं नु चन्द्रमसाहीना। पतिता विबुधालयात्। पतिता विबुधालयात्। किं नु चन्द्रमसाहीना। किं नु चन्द्रमसाहीना। पतिता विबुधालयात्। पतिता विबुधालयात्। रोहिणी ज्योतिषां श्रेष्ठा। रोहिणी ज्योतिषां श्रेष्ठा। श्रेष्ठा सर्वगुणान्विता। श्रेष्ठा सर्वगुणान्विता। रोहिणी ज्योतिषां श्रेष्ठा। रोहिणी ज्योतिषां श्रेष्ठा। श्रेष्ठा सर्वगुणान्विता। श्रेष्ठा सर्वगुणान्विता। किं नु चन्द्रमसाहीना पतिता विबुधालयात् रोहिणी ज्योतिषां श्रेष्ठा श्रेष्ठा सर्वगुणान्विता। का त्वं भवसि कल्याणी। का त्वं भवसि कल्याणी। त्वमनिन्दितलोचने। त्वमनिन्दितलोचने। का त्वं भवसि कल्याणी। का त्वं भवसि कल्याणी। त्वमनिन्दितलोचने। त्वमनिन्दितलोचने। कोपाद्वा यदि वा मोहाद्। कोपाद्वा यदि वा मोहाद्। भर्तारमसि ते क्षणे। भर्तारमसि ते क्षणे। कोपाद्वा यदि वा मोहाद्। कोपाद्वा यदि वा मोहाद्। भर्तारमसि ते क्षणे। भर्तारमसि ते क्षणे। का त्वं भवसि कल्याणि त्वमनिन्दितलोचने। कोपाद्वा यदि वा मोहाद् भर्तारमसि ते क्षणे। वसिष्ठं कोपयित्वा त्वं। वसिष्ठं कोपयित्वा त्वं। नासि कल्याण्यरुन्धति। नासि कल्याण्यरुन्धति। वसिष्ठं कोपयित्वा त्वं। वसिष्ठं कोपयित्वा त्वं। नासि कल्याण्यरुन्धति। नासि कल्याण्यरुन्धति। को नु पुत्रः पिता भ्राता। को नु पुत्रः पिता भ्राता। भर्ता वा ते सुमध्यमे। भर्ता वा ते सुमध्यमे। को नु पुत्रः पिता भ्राता। को नु पुत्रः पिता भ्राता। भर्ता वा ते सुमध्यमे। भर्ता वा ते सुमध्यमे। वसिष्ठं कोपयित्वा त्वं नासि कल्याण्यरुन्धति। को नु पुत्रः पिता भ्राता भर्ता वा ते सुमध्यमे। अस्मालोकादमुं लोकम्। अस्मालोकादमुं लोकम्। गतं त्वमनुशोचसि। गतं त्वमनुशोचसि। अस्मालोकादमुं लोकम्। अस्मालोकादमुं लोकम्। गतं त्वमनुशोचसि। गतं त्वमनुशोचसि। रोदनादति निःश्वासाद्। रोदनादति निःश्वासाद्। भूमि संस्पर्शनादपि। भूमि संस्पर्शनादपि। रोदनादति निःश्वासाद्। रोदनादति निःश्वासाद्। भूमि संस्पर्शनादपि। भूमि संस्पर्शनादपि। अस्मालोकादमुं लोकं गतं त्वमनुशोचसि। रोदनादति निःश्वासात् भूमि संस्पर्शनादपि। न त्वां देवीमहं मन्ये। न त्वां देवीमहं मन्ये। राज्ञः संज्ञावधारणात्। राज्ञः संज्ञावधारणात्। न त्वां देवीमहं मन्ये। न त्वां देवीमहं मन्ये। राज्ञः संज्ञावधारणात्। राज्ञः संज्ञावधारणात्। व्यञ्जनानि च ते यानि। व्यञ्जनानि च ते यानि। लक्षणानि च लक्षये। लक्षणानि च लक्षये। व्यञ्जनानि च ते यानि। व्यञ्जनानि च ते यानि। लक्षणानि च लक्षये। लक्षणानि च लक्षये। न त्वां देवीमहं मन्ये राज्ञः संज्ञावधारणात्। व्यञ्जनानि च ते यानि लक्षणानि च लक्षये। महिषी भूमिपालस्य। महिषी भूमिपालस्य। राजकन्यासि मे मता। राजकन्यासि मे मता। महिषी भूमिपालस्य। महिषी भूमिपालस्य। राजकन्यासि मे मता। राजकन्यासि मे मता। रावणेन जनस्थानाद्। रावणेन जनस्थानात्। बलाद् अपहृता यदि। बलात् अपहृता यदि। रावणेन जनस्थानाद्। रावणेन जनस्थानात्। बलाद् अपहृता यदि। बलात् अपहृता यदि। महिषी भूमिपालस्य राजकन्यासि मे मता। रावणेन जनस्थानात् बलात् अपहृता यदि। सीता त्वमसि भद्रं ते। सीता त्वमसि भद्रं ते। तन्ममाचक्ष्व पृच्छतः। तन्ममाचक्ष्व पृच्छतः। सीता त्वमसि भद्रं ते। सीता त्वमसि भद्रं ते। तन्ममाचक्ष्व पृच्छतः। तन्ममाचक्ष्व पृच्छतः। यथा हि तव वैदैन्यं। यथा हि तव वैदैन्यं। रूपं चाप्यति मानुषम्। रूपं चाप्यति मानुषम्। यथा हि तव वैदैन्यं। यथा हि तव वैदैन्यं। रूपं चाप्यति मानुषम्। रूपं चाप्यति मानुषम्। सीता त्वमसि भद्रं ते तन्ममाचक्ष्व पृच्छतः। यथा हि तव वैदैन्यं रूपं चाप्यति मानुषम्। तपसा चान्वितो वेषः। तपसा चान्वितो वेषः। त्वं राममहिषी ध्रुवम्। त्वं राममहिषी ध्रुवम्। तपसा चान्वितो वेषः। तपसा चान्वितो वेषः। त्वं राममहिषी ध्रुवम्। त्वं राममहिषी ध्रुवम्। सा तस्य वचनं श्रुत्वा। सा तस्य वचनं श्रुत्वा। रामकीर्तनहर्षिता। रामकीर्तनहर्षिता। सा तस्य वचनं श्रुत्वा। सा तस्य वचनं श्रुत्वा। रामकीर्तनहर्षिता। रामकीर्तनहर्षिता। तपसा चान्वितो वेषः त्वं राममहिषी ध्रुवम्। सा तस्य वचनं श्रुत्वा रामकीर्तनहर्षिता। उवाच वाक्यं वैदेही। उवाच वाक्यं वैदेही। हनुमन्तं द्रुमाश्रितम्। हनुमन्तं द्रुमाश्रितम्। उवाच वाक्यं वैदेही। उवाच वाक्यं वैदेही। हनुमन्तं द्रुमाश्रितम्। हनुमन्तं द्रुमाश्रितम्। पृथिव्यां राजसिंहानां। पृथिव्यां राजसिंहानां। मुख्यस्य विदितात्मनः। मुख्यस्य विदितात्मनः। पृथिव्यां राजसिंहानां। पृथिव्यां राजसिंहानां। मुख्यस्य विदितात्मनः। मुख्यस्य विदितात्मनः। उवाच वाक्यं वैदेही हनुमन्तं द्रुमाश्रितम्। पृथिव्यां राजसिंहानां। मुख्यस्य विदितात्मनः। स्नुषा दशरथस्याहम्। स्नुषा दशरथस्याहम्। शत्रुसैन्यप्रमाथिनः। शत्रुसैन्यप्रमादिनः। स्नुषा दशरथस्याहम्। स्नुषा दशरथस्याहम्। शत्रुसैन्यप्रमाथिनः। शत्रुसैन्यप्रमादिनः। दुहिता जनकस्याहम्। दुहिता जनकस्याहम्। वैदेहस्य महात्मनः। वैदेहस्य महात्मनः। दुहिता जनकस्याहम्। दुहिता जनकस्याहम्। वैदेहस्य महात्मनः। वैदेहस्य महात्मनः। स्नुषा दशरथस्याहम् शत्रुसैन्यप्रमादिनः। दुहिता जनकस्याहम् वैदेहस्य महात्मनः। सीता च नाम नाम्नाहम्। सीता च नाम नाम्नाहम्। भार्या रामस्य धीमतः। भार्या रामस्य धीमतः। सीता च नाम नाम्नाहम्। सीता च नाम नाम्नाहम्। भार्या रामस्य धीमतः। भार्या रामस्य धीमतः। समाद्वादश तत्राहम्। समाद्वादश तत्राहम्। राघवस्य निवेशने। राघवस्य निवेशने। समाद्वादश तत्राहम्। समाद्वादश तत्राहम्। राघवस्य निवेशने। राघवस्य निवेशने। सीता च नाम नाम्नाहम्। भार्या रामस्य धीमतः। समाद्वादश तत्राहम्। राघवस्य निवेशने। भुञ्जाना मानुषान् भोगान्। भुञ्जाना मानुषान् भोगान्। सर्वकामसमृद्धिनी। सर्वकामसमृद्धिनी। भुञ्जाना मानुषान् भोगान्। भुञ्जाना मानुषान् भोगान्। सर्वकामसमृद्धिनी। सर्वकामसमृद्धिनी। ततस्त्रयोदशे वर्षे। ततस्त्रयोदशे वर्षे। राज्ये केष्वाकुनन्दनम्। राज्ये चेष्वाकुनन्दनम्। ततस्त्रयोदशे वर्षे। ततस्त्रयोदशे वर्षे। राज्ये चेक्ष्वाकुनन्दनम्। राज्ये चेक्ष्वाकुनन्दनम्। भुञ्जाना मानुषान् भोगान् सर्वकामसमृद्धिनी। ततस्त्रयोदशे वर्षे राज्ये चेक्ष्वाकुनन्दनम्। अभिषेचयितुं राजा। अभिषेचयितुं राजा। सोपाध्याय प्रचक्रमे। सोपाध्याय प्रचक्रमे। अभिषेचयितुं राजा। अभिषेचयितुं राजा। सोपाध्याय प्रचक्रमे। सोपाध्याय प्रचक्रमे। तस्मिन् सम्भ्रियमाणे तु। तस्मिन् सम्भ्रियमाणे तु। राघवस्याभिषेचने। राघवस्याभिषेचने। तस्मिन् सम्भ्रियमाणे तु। तस्मिन् सम्भ्रियमाणे तु। राघवस्याभिषेचने। राघवस्याभिषेचने। अभिषेचयितुं राजा सोपाध्याय प्रचक्रमे। तस्मिन् सम्भ्रियमाणे तु राघवस्याभिषेचने। कैकेयी नाम भर्तारम्। कैकेयी नाम भर्तारम्। इदं वचनमब्रवीत्। इदं वचनमब्रवीत्। कैकेयी नाम भर्तारम्। कैकेयी नाम भर्तारम्। इदं वचनमब्रवीत्। इदं वचनमब्रवीत्। न पिबेयं न खादेयं। न पिबेयं न खादेयं। प्रत्यहं मम भोजनम्। प्रत्यहं मम भोजनम्। न पिबेयं न खादेयं। न पिबेयं न खादेयं। प्रत्यहं मम भोजनम्। प्रत्यहं मम भोजनम्। कैकेयी नाम भर्तारम् इदं वचनमब्रवीत्। न पिबेयं न खादेयं प्रत्यहं मम भोजनम्। एष मे जीवितस्यान्तः। एष मे जीवितस्यान्तः। रामो यद्यभिषिच्यते। रामो यद्यभिषिच्यते। एष मे जीवितस्यान्तः। एष मे जीवितस्यान्तः। रामो यद्यभिषिच्यते। रामो यद्यभिषिच्यते। यत्तदुक्तं त्वया वाक्यं। यत्तदुक्तं त्वया वाक्यं। प्रीत्या नृपतिसत्तम। प्रीत्या नृपतिसत्तम। यत्तदुक्तं त्वया वाक्यं। यत्तदुक्तं त्वया वाक्यं। प्रीत्या नृपतिसत्तम। प्रीत्या नृपतिसत्तम। एष मे जीवितस्यान्तः रामो यद्यभिषिच्यते। यत्तदुक्तं त्वया वाक्यं प्रीत्या नृपतिसत्तम। तच्चेन वितथं कार्यं। तच्चेन विततं कार्यं। वनं गच्छतु राघवः। वनं गच्छतु राघवः। तच्चेन वितथं कार्यं। तच्चेन विततं कार्यं। वनं गच्छतु राघवः। वनं गच्छतु राघवः। स राजा सत्यवाग्देव्या। स राजा सत्यवाग्देव्या। वरदानमनुस्मरन्। वरदानमनुस्मरन्। स राजा सत्यवाग्देव्या। स राजा सत्यवाग्देव्या। वरदानमनुस्मरन्। वरदानमनुस्मरन्। तच्चेन विततं कार्यं वनं गच्छतु राघवः। स राजा सत्यवाग्देव्या वरदानमनुस्मरन्। मुमोहवचनं श्रुत्वा। मुमोहवचनं श्रुत्वा। कैकेय्या क्रूरमप्रियम्। कैकेय्या क्रूरमप्रियम्। मुमोहवचनं श्रुत्वा। मुमोहवचनं श्रुत्वा। कैकेय्या क्रूरमप्रियम्। कैकेय्या क्रूरमप्रियम्। ततस्तु स्थविरो राजा। ततस्तु स्थविरो राजा। सत्ये धर्मे व्यवस्थितः। सत्ये धर्मे व्यवस्थितः। ततस्तु स्थविरो राजा। ततस्तु स्थविरो राजा। सत्ये धर्मे व्यवस्थितः। सत्ये धर्मे व्यवस्थितः। मुमोहवचनं श्रुत्वा कैकेय्या क्रूरमप्रियम्। ततस्तु स्थविरो राजा सत्ये धर्मे व्यवस्थितः। ज्येष्ठं यशस्विनं पुत्रं। ज्येष्ठं यशस्विनं पुत्रं। रुदन् राज्यमयाचत। रुदन् राज्यमयाचत। ज्येष्ठं यशस्विनं पुत्रं। ज्येष्ठं यशस्विनं पुत्रं। रुदन् राज्यमयाचत। रुदन् राज्यमयाचत। स पितुर्वचनं श्रीमान्। स पितुर्वचनं श्रीमान्। अभिषेकात् परं प्रियम्। अभिषेकात् परं प्रियम्। स पितुर्वचनं श्रीमान्। स पितुर्वचनं श्रीमान्। अभिषेकात् परं प्रियम्। अभिषेकात् परं प्रियम्। ज्येष्ठं यशस्विनं पुत्रं रुदन् राज्यमयाचत। स पितुर्वचनं श्रीमान् अभिषेकात् परं प्रियम्। मनसा पूर्वमासाद्य। मनसा पूर्वमासाद्य। वाचा प्रतिगृहीतवान्। वाचा प्रतिगृहीतवान्। मनसा पूर्वमासाद्य। मनसा पूर्वमासाद्य। वाचा प्रतिगृहीतवान्। वाचा प्रतिगृहीतवान्। दद्यान्न प्रतिगृह्णीयान्। दद्यान्न प्रतिगृह्णीयान्। न ब्रूयात् किञ्चिदप्रियम्। न ब्रूयात् किञ्चिदप्रियम्। दद्यान्न प्रतिगृह्णीयान्। दद्यान्न प्रतिगृह्णीयान्। न ब्रूयात् किञ्चिदप्रियम्। न ब्रूयात् किञ्चिदप्रियम्। मनसा पूर्वमासाद्य वाचा प्रतिगृहीतवान्। दद्यान्न प्रतिगृह्णीयान्। न ब्रूयात् किञ्चिदप्रियम्। अपि जीवितहेतोर्वा। अपि जीवितहेतोर्वा। रामः सत्यपराक्रमः। रामः सत्यपराक्रमः। अपि जीवितहेतोर्वा। अपि जीवितहेतोर्वा। रामः सत्यपराक्रमः। रामः सत्यपराक्रमः। स विहायोत्तरीयाणि। स विहायोत्तरीयाणि। महार्हाणि। महायशाः। महार्हाणि महायशाः। स विहायोत्तरीयाणि। स विहायोत्तरीयाणि। महार्हाणि महायशाः। महार्हाणि महायशाः। अपि जीवितहेतोर्वा रामः सत्यपराक्रमः। स विहायोत्तरीयाणि महार्हाणि महायशाः। विसृज्य मनसा राज्यं। विसृज्य मनसा राज्यं। जनन्यै मां समादिशत्। जनन्यै मां समादिशत्। विसृज्य मनसा राज्यं। विसृज्य मनसा राज्यं। जनन्यै मां समादिशत्। जनन्यै मां समादिशत्। साहं तस्याग्रतस्तूर्णं। साहं तस्याग्रतस्तूर्णं। प्रस्थिता वनचारिणी। प्रस्थिता वनचारिणी। साहं तस्याग्रतस्तूर्णं। साहं तस्याग्रतस्तूर्णं। प्रस्थिता वनचारिणी। प्रस्थिता वनचारिणी। विसृज्य मनसा राज्यं जनन्यै मां समादिशत्। साहं तस्याग्रतस्तूर्णं प्रस्थिता वनचारिणी। न हि मे तेन हीनाय। न हि मे तेन हीनाय। वासस्वर्गेऽपि रोचते। वासस्वर्गेऽपि रोचते। न हि मे तेन हीनाय। न हि मे तेन हीनाय। वासस्वर्गेऽपि रोचते। वासस्वर्गेऽपि रोचते। प्रागेव तु महाभागः। प्रागेव तु महाभागः। सौमित्रेर्मित्रनन्दनः। सौमित्रेर्मित्रनन्दनः। प्रागेव तु महाभागः। प्रागेव तु महाभागः। सौमित्रेर्मित्रनन्दनः। सौमित्रेर्मित्रनन्दनः। न हि मे तेन हीनाय वासस्वर्गेऽपि रोचते। प्रागेव तु महाभागः सौमित्रेर्मित्रनन्दनः। पूर्वजस्यानुयात्रार्थे। पूर्वजस्यानुयात्रार्थे। द्रुमचीरैरलङ्कृतः। द्रुमचीरैरलङ्कृतः। पूर्वजस्यानुयात्रार्थे। पूर्वजस्यानुयात्रार्थे। द्रुमचीरैरलङ्कृतः। द्रुमचीरैरलङ्कृतः। ते वयं भर्तुरादेशं। ते वयं भर्तुरादेशं। बहुमान्यदृढव्रताः। बहुमान्यदृढव्रताः। पूर्वजस्यानुयात्रार्थे द्रुमचीरैरलङ्कृतः। ते वयं भर्तुरादेशं बहुमान्यदृढव्रताः। प्रविष्टा स्म पुरा दृष्टं। प्रविष्टा स्म पुरा दृष्टं। वनं गम्भीरदर्शनं। वनं गम्भीरदर्शनं। प्रविष्टा स्म पुरा दृष्टं। प्रविष्टा स्म पुरा दृष्टं। वनं गम्भीरदर्शनं। वनं गम्भीरदर्शनं। वसतो दण्डकारण्ये। वसतो दण्डकारण्ये। तस्याहम् अमितौजसः। तस्याहम् अमितौजसः। वसतो दण्डकारण्ये। वसतो दण्डकारण्ये। तस्याहम् अमितौजसः। तस्याहम् अमितौजसः। प्रविष्टा स्म पुरा दृष्टं वनं गम्भीरदर्शनं। वसतो दण्डकारण्ये तस्याहम् अमितौजसः। रक्षसापहृता भार्या। रक्षसापहृता भार्या। रावणेन दुरात्मना। रावणेन दुरात्मना। रक्षसापहृता भार्या। रक्षसापहृता भार्या। रावणेन दुरात्मना। रावणेन दुरात्मना। द्वौ मासौ तेन मे कालो। द्वौ मासौ तेन मे कालो। जीवितानुग्रहः कृतः। जीवितानुग्रहः कृतः। द्वौ मासौ तेन मे कालो। द्वौ मासौ तेन मे कालो। जीवितानुग्रहः कृतः। जीवितानुग्रहः कृतः। ऊर्ध्वं द्वाभ्यां तु मासाभ्याम्। ऊर्ध्वं द्वाभ्यां तु मासाभ्याम्। ततस्तक्ष्यामि जीवितम्। ततस्तक्ष्यामि जीवितम्। ऊर्ध्वं द्वाभ्यां तु मासाभ्याम् ऊर्ध्वं द्वाभ्यां तु मासाभ्याम् ततस्त्यक्ष्यामि जीवितम्। ततस्त्यक्ष्यामि जीवितम्। रक्षसापहृता भार्या रावणेन दुरात्मना द्वौ मासौ तेन मे कालो जीवितानुग्रहः कृतः। ऊर्ध्वं द्वाभ्यां तु मासाभ्यां ततस्त्यक्ष्यामि जीवितम्। इत्यार्षे श्रीमद् श्रीमद् रामायणे रामायणे वाल्मीकीये आदिकाव्ये आदिकाव्ये चतुर्विंशतिसहस्रिकायां चतुर्विंशतिसहस्रिकायां संहितायां संहितायां सुन्दरकाण्डे सुन्दरकाण्डे हनुमज्जानकी संवादो नाम हनुमज्जानकी संवादो नाम त्रयस्त्रिंशः सर्गः। त्रयस्त्रिंशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम।